उत्तिष्ठ गोविंद उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्री स्वामिनि सिद्धजनप्रिय ज्ञानशीले जीवे गणेश जयते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशेखरेन्द्रवनिताभिरक्षिते वृषशैलनाथदयते दयानिधे अत्यादिसप्तऋषयसमुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्ना शेषादिशेखर विभो तव सुप्रभातम् पञ्चाननाब्जभवषण्मुखवासवाभ्यः त्रैविक्रमादिचरितं विबुधास्तुवन्ति वासापतिं पठति वासरशुद्धिमारात् शेषादिशेखर विभो तव सुप्रभातम् ईशप्रफुल्ल सरसीरुहनारिकेल पूजद्रुमादिसमनोहर पालिकानाम् आवातिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम् उन्मीलनेत्रयुगमुत्तमपञ्चरस्ताः प्रात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमदकेलिसुरां पठन्ति शेषाद्रिशेखर विभो तव सुप्रभातम् तन्त्री प्रकर्ष मधुरस्वनयापि पञ्च गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसकत्करचारुरम्यम् शेषाद्रिशेखर विभो तव सुप्रभातम् वृन्दावली च मकरन्दरसानुविग्रहङ्कारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम् योषाकनेन वरदग्निविमध्यमाने गोशालये सततिमन्तन तीव्रघोषा रोषात्कलिम्बिरधरेण उपश्य कुम्भा शेषाद्रिशेखर विभो तव सुप्रभातम् पद्मे समित्र शतपत्रगतानि वर्गा
निजशीर्षदेशा श्रीवेङ्कटाचलपते तव सुप्रभातम् दाटीसुते विमलराज मृगाधिराज नागाधिराज गजराज हयाधिराजा स्वस्वाधिकार महिमाधिकमर्दयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् सूर्येन्दु भौम बुधवार्पणि काव्य सौरि सर्वानुकेतु दिवि षट्परिषत् प्रदाना कर्ता सदा सचरमावधि दास दासा श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वत्पादधूलि परितस्फुरितोत्तमाङ्गा स्वर्गापवर्ग निरपेक्ष निजान्तरङ्गा कल्पागमाकलनया कुलकालवन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वद्गोपुराग्रशिखराणि निरीक्षमाना स्वर्गापवर्ग पदवी परमं श्रयन्ता मर्त्यामनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीभूमिनायक दयाति गुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्त गरुडादिगजसाङ्गे श्रीवेङ्कटाचलपते तव सुप्रभातम् हरिः ओम् ఏడుకొండలవాడ వెంకటరమణ గోవింద చూచుకొండ శ్రీ శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క ఆలయం తెల్లవారుజామున 5 గంటల నుంచి కూడా మహిళా మంత్రులందరూ కూడా స్వామివారికి సుప్రభాతం సేవ చేస్తున్నారు. అందులో భాగంగా స్వామివారికి నిత్యాహారతిస్తున్నారు. నమో వెంకటేశాయ.